శ్రీమాత్రే నమ మోకపంచశతి పాదారు వింద శతకములోని నలభై ఒకటవ శ్లోకం నుండి యాభై శ్లోకం వరకు ప్రచండార్తిక్షోభ ప్రథమ సుహృదే ప్రాతిభసరిత్ ప్రవాహ ప్రోదీ కరణ జలదాయ ప్రణమతాం ప్రతిపాయ ప్రౌఢే భవతమసి కామాక్షి చరణ प्रसादौन्मुख्याय स्पृहयति जनोऽयम् जननि ते मरुद्भिः संसेव्या सततमपि चाञ्चल्यरहिता सदारुण्यम् यान्ति परिणति दरिद्राणशुषमाम् गुणोत्कर्षान्माञ्जीरका कलकलैस्तर्जनपटुः प्रवालम् कामाक्ष्याः परिहसति पादाब्जयुगळी जगद्रक्षा दक्षा नळिनरुचिशिक्षा पटुतरा सुरैर्नम्या रम्या सततमभिगम्या बुधजनैः द्वयी लीला लोला श्रुतिसुप्सुरपालादिमुकुटी तटिसीमा धामा जयति तव कामाक्षिपदयोः गिराम् दूरौ जोरौ स्कृत कृतजगत् परित्राणौ शोणौ निहृदयलीलैकनिपुणौ नखैस्मेरौ सारो निगमवचसां खण्डित भव ग्रहोन्मादौ पादौ तव मनसि कामाक्षि कलये का अविश्रान्तम् पङ्कम् यदपि कलयन्यावकमयम् निरस्यन् कामाक्षि प्रणमनजुषाम् पङ्कमखिलम् तुलाकोटिद्वन्द्वम् दधदपि च गच्छन्नलताम् गिराम् मार्गम् पादो गिरिवरसुते लङ्घयति ते प्रवाळम् सव्रीडम् विपिनविवरे वेपयति या स्फुरल्लीलम् अधिक अधिकबालम् वदति या नवां सन्ध्याम् वन्ध्याम् विरचयति या वर्धयतु सा शिवम् मे कामाक्ष्याः पदनलिनपाटल्यलहरी किरण्योत्स्नारीतिम् नखमुखरुजाहंसमनसाम् वितन्वानः प्रीतिम् विकसदमलाम्भोरुहरुचिः प्रकाशश्रीपादः तव जननिकामाक्षित ते शरत्कालप्रौढिम् शशिशकलचूडप्रियतमे नखाम् कूरस्मेरा द्युतिविततिद् सुखम् कृतस्नानम् ज्ञानामृतम् अमलमास्वाद्यनियतम् उदञ्चन्मञ्जीरा स्फुरणमणिदीपे मम मनो मनोज्ञे कामाक्ष्याः चरणमणिहर्म्ये विहरताम् भवाम्भोधौ नौकाम् जडिमविपिने पावकशिखाम् अमर्त्येन्द्रादीनाम् अधिमुकुटमुत्तम् सकलिकाम् जगत्तापे ज्योत्स्नाम् अकृतकवचः पञ्जरपुटे शुकस्त्रीम् कामाक्ष्या मनसि कलये का पादयुगली परात्मप्राकाश्य प्रतिफलनचुञ्चुः प्रणमताम् मनोज्ञस्त्वत्पादो मणिमुकुरमुद्राम् कलयते का यदीयाम् कामाक्षी प्रकृतिमसुनाशोदगदशा विधा चेष वलरीपुवधूटी करा